सब संगवारी मन ला जय जोहार, जय छत्तीसगढ़। संगवारी हुआ जम्मो संगवारी मन ला सुबह के राम राम। और संगवारी हुआ सुबह के टाइम हो गए है और ब्लॉग की शुरुआत मैं सुबह ले करत हूँ। और आज हमारे यहाँ पूजा हुआ थी वह मंदिर पूजा, तो आप मन बिल्कुल मोर ब्लॉग वीडियो में बने रही हो। और मोर देरानी यहाँ आगे हवा और ये जोर जोर है। संगवारी हुआ ये रहीस पूजा के स्थान जी हाँ भी पूजा होने वाला है वह। और एथी बर पूजा के सब सामग्री है हमन एक जगह रख डरी हमन। और मोर देवर और देवरानी अभी पूजा में बैठने वाला है। ये रही संगवारी हमारे घर के मंदिर। और संगवारी हुआ ये रही महाराज जी अभी पूजा करवाए। ओम नमः शिवाय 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 शिवाय। हाँ पैसा डाल दे पूरा। हाँ वो जो निकाले नहीं डाल दे जल्दी। दीदी पलंग पर चले। आय नमः माधवाय नमः ओम हम गोविंदाय नमः। हाथ धो। अपराधकं दोषं भक्त्या ममानुकं वयं। चावल को रखा भाई। भाभी फूल ध्यान कर जाओ। हरे ओम ओम गणान्वः गणपते गुंगवामहे निधिनान्वः निधिपते गुंगवामहे वसुमम आहम जाने गर्वतुं स्थापयामि। नमो नमः वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देवं सर्वकार्य। स्वाहा ओम समानाय स्वाहा ओम उदयनाय। अच्छा कस के दे बढ़िया मम हाथ रहे। ओम दशांगं मुगलं लोकं मंडलम ईशापितं देवेवासुलावाप्ते सर्वे जनमने जनमनं भजति छुआ दो। हाँ साइड में बलं मया देवः स्थापितं तेनमेव शुक्लावाप्तिर्भर्वे जनमने जनमनं शोभनमारक्तं सुवागनं सुखवर्धनं सुखदं चैवं सेन्दुरं प्रतिगितां अनुग्रहमण्डल देवता। एक चढ़ा दो हो जाए। और कुमकुम गुलाल है तुरंत। हाँ बस। ओम कुमकुमस्या कामनं कामाय सम्भवः। ओम कस्य नमः। ओम एताजनं पञ्चामृतं देवयं यराधनाथं सर्वज्ञं रं पञ्चामृतं स्नानं सकला खटखटाने दधे। ओम सहस्रावहरेशं सहस्राकषाय परमेश्वर। दे मैया अचरम को छोड़ा भगवान पर आए। चंदनम वन्दे नित्यमालक्ष्मी पदे ग्लौकावसन्तो मया दत्तं बेलपत्ता। हरे ओम ओम। प्रसाद में डाल देना, प्रसाद में लगी। गणेश जी की ध्यान करना है, कार्तिक की ध्यान करना है। कालाभिसन्तो यस्य प्राणाचरन्तो मामहेतेषु कश्चरमा। जय गिरिजापते दीन दयाला तथा सदागतपति बाला अंग गौरी शीर्षकं नमहाय मुनमाला सहमहाय वस्त्रकालवागंबर सोहे मैं नामादुके हरे लारे आम अंग सोहन सविनारे श्री भगवान सदाशिवाय नमः। ओम नंद गणेश सर्वस्वं समाभूतं काल महाकाल कपाल। ओम गुणातीतं नंदेश्वर तक ढह जाकर तो नंदेश्वर ढह को जाकर है ना, तब जाके हुआ ढाल बढ़ा दे। ओम नमामि सविनाम निरामरूपम विभं व्याकमं निर्गुणं निर्गुणं निराम सीतामकाशं काशं मवासं भजेऽहं। निरायकारमारमूलं तुरीयं ज्ञान संसारकालं कृपालं मनोनबुद्धे वेदं। चालू कर ले। धर्मकामस्यानिमित्तकाय नंदी भगवते वागीश्वरं यथानामं बटुकनाथाय सर्वे यथालोकाय नाम परमेश्वराय। तीन बार बताएं। हाँ ऐसे हाँ। अरे तो पानी पहले पानी नहीं, वही लोटा में पानी। हाँ पानी में नहीं। हाँ दो बेटा धार दो ना, लोटा मत धार दो। हाँ हाँ चल बेटा तेरा कर। श्री नंदीश्वराय महाराजाय कालोकाय नामहं। अब कागज ओम नमः। बस बस फिर पानी दो बेटा। हाँ ला दे भैया पानी ले। ओम पापोऽहं। ओम पापोऽहं पापमहं पापानमं पापसंभवः त्राहि मां विवेकार्थं सर्वपापं हरो। ओम शुद्धो रा शुद्धो शुद्धो नामं परमेश्वरः। ओम नंदीश्वरं पद्मादिकं ओम नंदीश्वरं पद्मादिकं महेश्वरः। ओम नमः शिवाय नमः। एकास्वादमासमहाभूतं सर्वादि सकलसुखमाचर। ओम महापायन ओम नंदीश्वरं पद्मादिकं लोकाभिरामं। ओम नंदीश्वरं व्रजमालिकं महेश्वरः नमः शिवाय नमः। छोड़ देबे ओम नमः शिवाय ठीक है डाल जा एक एक चरू दोनों डाल दे। हरे ओम ओम नमः संभवाय च नमः भवाय नमः शिवशंकराय च नमः। ओम गंगा च यमुना चैवं यजुरे चैवं चंद्रभागम सरस्वती कावेरी कृष्णवेणी च गंगा च महानदी। नंदेश्वर नाम ओम नमः शिवाय नमः। मया दत्तमा सुरबहिं बेपत्र। ओम नावेदमास्वादोसहायुक्तमं जहार भक्तभोजं।